सम्भाषणम् पुत्राभ्याम् सह जनन्याः सम्भाषणम् अम्ब कोऽपि भिक्षुकः आगतवान् भवान् एव तस्मै एकम् नाणकम् ददातु भोः अहम् पठामि भवती एव भिक्षुकाय ददातु भवते कार्यं न रोचते अहमेव करोमि सर्वं कार्यम् भिक्षुकः नानकं नेच्छति ओदनम् इच्छति अहं भिक्षुकाय ददामि भवान् जलं पूरयतु जलं पूरयामि खादितुं पि किमपि ददातु भवते भोजनम् एव ददामि पञ्चनिमेषान् तिष्ठतु भोजनम् अनन्तरं प्रातः भगिन्यै भवती यत् दत्तवती तत् मह्यमपि ददातु भवान् केवलं खादति न पठति न वा कार्यं करोति भोजनं कृत्वा कुत्र गच्छति अहं सार्वजनिकं पुस्तकालयं गच्छामि अम्ब माम् अपि पुस्तकालयं नयतु अहं द्रष्टुम् इच्छामि अस्तु अद्य दशवादने गच्छामः अम्व एतानि पुस्तकानि किमर्थं अत्र स्थापितवन्तः केचन पुस्तकानि द्रष्टुमिच्छन्ति केचन क्रेतुमिच्छन्ति क्रेतुम ये इच्छन्ति ते केवलं बहिः पुस्तकानि पश्यन्ति प्रबंधं लेखितुं अपि इतः पुस्तकानि नयन्ति किं अत्र सर्वविधानि अपि पुस्तकानि भवन्ति केचन कथापुस्तकं पठितुम् इच्छन्ति केचन भाषणं सज्जीकर्तुम् इच्छन्ति अन्ये केचन बालकेभ्यः सङ्ग्रहीतुं शक्नुवन्ति अतः सर्वाणि अपि स्थाप यंती। अत्र पुस्तकानि स्वीकर्तुम् किम् सदस्याः आम् अत्र सा व्यवस्था समीचीना अस्ति नूतनानि स्वीकर्तुम् पुरातनानि पुस्तकानि प्रत्यर्पयितुम् सदस्याः आगच्छन्ति तर्हि वयम् सख्यः मिलित्वा अत्र आगच्छामः अधिकान् विषयान् सङ्ग्रहीतुम् शक्नुमः अनुजमपि आनयतु सोऽपि पुस्तकपठनाभ्यासम् करिष्यति